सत्राध्यक्ष महोदयः, अत्र वेव्स इति संस्थया आयोज्यमानायाम् अस्यां सभायां विराजमानः विविध दिग्भागेभ्यः समागतः तत्तच्छास्त्रनिष्णातः विद्वांसः, सर्वप्रथमं वेव्स इति संस्थायाः आभारं विभर्मि यैर् अहम् अत्र अस्यां संगोष्ठ्याम् आमन्त्रितः। अहम श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये भारतवर्षे देहली स्थे व्याकरण विभागे अध्यापनरतः। अद्यतन सामाजिक संदर्भे अक्षसूक्तस्य वैशिष्ट्यम् इति विषयम् अधिकृत्य स्वकीयं वक्तव्यं प्रारभे। देवस्य काव्यम् इत्युच्यमानोऽयं वेदः अस्माकं पुरतो बहुविधरीत्या नाना विषयान् समुपस्थापयति। तत्र केवलम् आध्यात्मिकं गाम्भीर्यं धार्मिकोपदेशः देवस्तुतिपराश्च मन्त्रा एव न विद्यन्ते, अपि तु सामाजिकजीवनस्य लोकजीवनस्य वा विविधदशानां विलक्षणं चित्रणम् अत्र अवलोकयितुं शक्यते। अधिदशं मण्डलं चतुस्त्रिंशत्तम सूक्तमपि तादृशेषु विलक्षणेषु सूक्तेषु अन्यतमं वर्तते। अस्य सूक्तस्य ऋषिः ऐलूषकवशः, सामान्यरूपेण द्रष्टुप् छन्दः, सप्तममन्त्रस्य च जगति छन्दः, अक्षश्च देवता वर्तते। अत्र सूक्ते चतुर्दशमन्त्रास्सन्ति। सामान्यरूपेण कस्यचिदाख्यानं कश्चिदन्यो वर्णयति, परम् अस्य सूक्तस्य इदं वैशिष्ट्यं वर्तते यत् अत्र साक्षात् व्यसनपतितस्य द्यूतकरस्य मुखात् तदीयाया दुर्दशायाः वर्णनम् अस्माभिः श्रूयते। वर्णनशैली अत्यन्तमेव मनोरमा विद्यते। अद्यतने काले यदा समाजे नानाविधानि व्यसनानि दृश्यन्ते, तन्निवारणस्य कः पन्था इत्येतदृशा विचारयितुं विलक्षणं वैदिकसूक्तमिदं प्रेरयति। तस्मान् नूनमेव आधुनिकसन्दर्भे सूक्तमिदं प्रासङ्गिकम्। व्यसनपतितो जनः न केवलम् आत्मानम् अवसादयति, अपि तु तदीयः परिवारोऽपि शोचनीयां दशां कथमापद्यत इत्यवलोकनीयम् इदं सूक्तम्। सर्वव्यसनप्रतीकभूतं द्यूतं वर्तते। अक्षसूक्ते वर्णितमिदं द्यूतं वस्तुतः सर्वव्यसनानां प्रतीकं वर्तते। क्रीडा, धनार्जनम्, अन्तर्जालप्रयोगः, मनोविनोदः चेत्यादि जीवने सर्वम् आवश्यकं भवति, परम् एषां स्वलक्ष्यं विहाय विवेकरहितम् अतिमात्रं सर्वकालं वा सेवनं महते कष्टाय व्यसनाय च कल्पते। मादकपदार्थसेवनप्रवृत्तिरपि यूनां शक्तिं क्षपयति, परिवारांश्च विखण्डयति। अन्याय्यैः उपायैः अर्जितस्य धनसङ्ग्रहस्य प्रवृत्तिः भ्रष्टाचारं जनयति। द्यूतकरस्य इदं वृत्तं न केवलं कस्यचित् कालविशेषस्य घटना अस्ति, अपि तु सर्वकालेषु इमानि वृत्तानि उपलभ्यन्ते। बुद्धिमन्तः, सज्जनाः, विद्वांसो, राजानः, नलयुधिष्ठिरादयश्चापि द्यूतादि व्यसनैः अभिभूताः महतीर्विपदो विशेहिरि। किं पुनः साधारणो जनः? अद्य बालाः, किशोराः, युवानः, प्रौढाश्च स्वकार्यम् उपेक्ष्य दूरभाषादि माध्यमेन सर्वकालम् अन्तर्जाले रममाणाः दृश्यन्ते चेत् इदमपि व्यसनस्य अपरं स्वरूपमेव वर्तते। एभिः तेषां महती कालहानिर्भवति यदि ते कथञ्चित् स्वल्पकालाय अपि निवार्यन्ते, तदा ते उपाविष्टाः भवन्ति। केचन स्वल्पकाले एव महाधनाः भूषन्ति, तत्कृते एतत् कमपि उपायम् अवलम्बन्ते। तदीयाः विविधाः परिणामाः समाजे चौर्य, हत्या, लुण्ठनादिषु विविधरूपेषु अवलोकयितुं शक्यते। व्यसनपतितस्य द्यूतकरस्य मनोवैज्ञानिकी दशा अस्माभिः द्रष्टुं शक्यते। क्रीडाकाले व्यसनी द्यूतकरः तथानन्दमनुभवति
यथा मौजवतीं सोमलताम् उपलभ्य आनंदोनुभूयते। सोमस्यैव मौजवत सोम सोमस्यैव मौजवतस्य भक्षः। स यदा द्यूतक्रीडां हातुमिच्छति तदा द्यूतफलके इरिणे वरवृताना अक्षास्तमाकर्षयन्ति। स च पुनः द्यूतसभां तथैव गच्छति यथा जारिणी जारमभिसर्तुं याति। एमे देशां निष्कृतं जारिणीव। सर्वाञ्जेष्यामि इति आत्मविश्वासबलात् स द्यूते पुनः पुनः प्रवर्तते। सभामेति कितवः पृच्छमानो जेष्यामि इति तन्वा शूशुजानः सर्वां च सम्पत्तिं नाशयति। तस्य पारिवारिकदशाया पारिवारिक्याः दशायाः विषये चिन्त्यते चेत् अस्मिन् सूक्ते द्यूतकरः स्वेषां पारिवारिकाणामपि मार्मिकीं दशां वर्णयति। प्रायशः पञ्चसु मन्त्रेषु तस्य पत्न्याः स्थितिस्तेन चर्चिता। या अनुव्रता अकोपना मृदुस्वभावा सुहृदान् कृते अपि अनुकूला पत्नी तामपि असौ उपैक्षत। नमामि मेथ न जिहीड एषा शिवा सखिभ्य उत मह्यमासीत्। अक्षस्य अहम् एकपरस्य हेतोः अनुव्रतां जायामप्यरोधम्। एतादृशस्य हितवस्य पत्नीम् अन्ये अवमन्यन्ते, अन्ये जायां परिमृशन्त्यस्य। तद्वियुक्ताया अपि जायाया दशा तु कल्पयितुं शक्यते। जाया तप्यते कितवस्य हीना इत्यनेन स्पष्टं जायते यत् उपेक्षिता वियुक्ता तदीया पत्नी परिवारस्य समाजस्य वा उपालम्भान् कथं कथमपि सहमाना संतप्यते। स द्यूतकरः अन्येषां सौभाग्यशालिनीः जायाः दृष्ट्वा ताभिः स्त्रीभिः अलङ्कृतान् गेहान् अवलोक्य स्वपत्न्याश्च प्रदशां वीक्ष्य चेखिद्यते। स्त्रियं दृष्ट्वाय कितवां ततापान्येषां जायां सुकृतं च योनिम्। जायया सहैव द्यूतकरस्य मातापि पुत्रस्य तादृशीं शोचनीयां दशां दृष्ट्वा दूयते। जाया तप्यते कितवस्य हीना माता पुत्रस्य चरतः क्व स्वित्। जायायां विरुद्धायां तस्यां श्वश्रूरपि तं निन्दति। द्वेष्टि श्वश्रूरप उणद्धि जाया। कोऽपि तस्मै प्रार्थितं धनं न ददाति। यदा स सैनिकैर्बध्यते तदा तदीया भ्रातरः पितरावपि नैनं वयं जानीम इत्युक्त्वा तमुपेक्षन्ते। अपि च ते पारिवारिका अपि विवशीभूय राजकर्मिभ्यस्तद्बन्धनार्थं निवेदयन्ति। पिता माता भ्रातर एनमाहुर्न जानीमो नयता बद्धमेतम्। एवमेव केनापि मदिरादिकेन दुर्व्यसनेन ग्रस्तस्य जनस्य परिवारे कलहानां वृत्तानि भूयांसि श्रूयन्ते अवलोक्यन्ते च। सामाजिकी दशाया तस्य कीदृशी अनुमातुं शक्यते। अयम् आक्षिकः द्यूत दुर्व्यसनं गतो यथा पतितः आचारभ्रष्टो जातः तथैवान्ये दुर्व्यसनिनोऽपि जायन्त एव। व्यसन पंक मग्ने जाते ततो मुक्तिर दुष्करा भवति। तस्याः पत्नी अपि अपमान भाग भवति। पारिवारिका अपि ततो मुक्तिं कामयन्ते। ऋणभाराधिक्येन मत्तु धनं न याचेत इति धिया बांधवा अपि छिन्न संपर्काः भवन्ति। तस्यां दशायां चौर्यकर्मणोऽपि इच्छा जागर्ति। आक्षिकस्य अनेन विवरणेन ज्ञायते संभ्रान्तोऽपि जनः कस्मिन्नपि व्यसने निमज्जति चेत् तदीया प्रतिष्ठा नूनम् अपचीयते। एवंविधा दुर्व्यसनिनो जनाः न केवलं स्वकीयं स्वास्थ्यं मानं परिवारस्य च सौहार्दं नाशयन्ति अपि तु समाजस्य वातावरणमपि दूषयन्ति। एकस्मात् व्यसनात् नानाव्यसनानां परंपरा उद्भवति। एकस्मिन् व्यसने गहनतया लिप्ते सति मानवः स्वतः एव व्यसनान्तरेषु अपि लिप्यते।
इत्यत्र संकेतः। आक्षिकाय यदा न कूपी धनं ददाति तदा स्वाभिलषितं प्राप्तुं स चौर्यमपि कर्म आरभते इति संकेतयति ऋषि। धननाशे सति एवं विधाः जनः परधनहरणादिकेषु उपायेषु फलादिव नियोज्यन्ते। भक्षाणां महिमा यदि अत्र विभीतको नाम वृक्ष विशेष तद्विकार एव अत्र विभीदक शब्दवाच्य तत्काष्ठेन निर्मितस्य अक्षस्य अस्मिन् प्रसंगे महिमगानं द्यूतकरण पदे पदे कृतम्। वस्तुतः अस्य सूक्तस्य देवता अपि अक्ष एव वर्तते। तत्र स्वयं राजापि इमान् नमति राजाचित् एभ्यो नम इति कृणोत् इति कृणोति इदं सत्यमेवास्ति यन्नल युधिष्ठिरादिभिः प्रसिद्धैः नृपतिभिः येषां प्रभावेण महत्कष्टं सूढं। नवमे मन्त्रे येषामक्षाणां महद्वैलक्षण्यं प्रतिपादितम्। एते नीचैः द्यूतफलके सन्तः अपि उपरि स्फुरन्ति आक्षिकस्य हृदयोपरि बुद्धौ वा तिष्ठन्ति इत्येव तात्पर्यम्। सूक्तस्य सन्देशः महत्वपूर्णो वर्तते। द्वादशे मन्त्रे विषण्णो द्यूतकरः अक्षाणां पुरतः विनम्रीभूय स्वकीयान् उद्गारान् प्रकाशयन् अक्षाणां राजानं संस्मृत्य प्रतिजानीते नाहम् अक्षैर्धनार्जनं करिष्यामि इति। तत्रात्मवृत्ताधारेण स उपदिशति अक्षैर्मा दिव्यः कृषिवित् कृषस्व। कृषिकार्यम् अत्र आधुनिकसन्दर्भे स्वीय व्यवसायस्य उपलक्षणं वर्तते। अत्र इदं ध्येयं यत् अस्मिन् प्रसंगे तत्र बहुविधा प्रार्थना तेन देव तत्र कृता वर्तते। वस्तुतः यत् धनम् अस्माभिः प्राप्यते तदपि बहुमत्वा तत्र मोदितव्यम् इत्येव सन्देशः। वित्ते रमस्व बहुमन्यमानः बहुधनार्जनाय अनैतिकाः उपायाः नैव अवलम्बनीयाः। तत्र सवितृविषयिणी श्रद्धा अपि अत्र द्रष्टुं शक्यते। स्थानद्वये मन्त्रद्वये अत्र सवितुः अपि स्मरणं तत्र द्यूतकरेण कृतम्। वस्तुतः वक्तुं शक्यते यत् अस्मात् द्यूतात् यो हि न केवलं एकं व्यसनं वर्तते अपि तु अन्येषां व्यसनानां जनकं वर्तते। तस्मात् इतो मोक्ष एव ग्राह्यः। अहं पुनरेकवारं भवतां समेषां कृते स्वकीयं धन्यवादं ज्ञापयन् अत्यन्तमेव आनन्दम् अभिव्यनज्मि। नमस्काराः, धन्यवादाः।